इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधीतिवारी। आदौ मुख्यवार्ताः। जम्मूकश्मीरे विधानसभा निर्वाचनस्य तृतीयाय अन्तिमाय च हरियाणायाम् एकस्मै चरणाय च प्रचाराभियानं सजवं प्रवर्धते। अद्य विश्व पर्यटन दिवसः समाचर्यते। अत्रावसरे उपराष्ट्रपतिः जगदीप धनखडः अकथयत् यत् पर्यटनं मानवतायाः बन्धनं कल्पयति। भारत उज्बेकिस्तान देशाभ्याम् अद्य ताशकन्दे द्विपक्षीय निवेश सन्धौ हस्ताक्षरं विहितम्, येन हि उभयोः देशयोर्मध्ये निवेशकेभ्यः सुरक्षा सुनिश्चिता जाता। शिगेरू इशिबा इत्येषः जापानदेशस्य नवीन प्रधानमन्त्री पदाय सुसन्नद्धो वर्तते। अपि च क्रिकेट प्रतिस्पर्धायां कानपुरे जातायां द्वितीयायाम् अन्तिमायां च क्रिकेट निकष स्पर्धायां भारतीय दलं विरुध्य बांग्लादेश दलेन प्रथमे द्वन्द्वे त्रयाणां स्तोभानां हानिपुरस्सरं 70 धावनाङ्काः समर्जिताः। इदानीं वार्ताः विशदीकृत्य। जम्मूकश्मीरे विधानसभा निर्वाचनस्य तृतीयाय अन्तिमाय च चरणाय प्रचाराभियानं सजवं प्रवर्धते। जम्मूकश्मीरे एतस्मिन् अन्तिमे चरणे 40 विधानसभा क्षेत्रेभ्यः मंगलवासरे मतदानं भविष्यति। मतदातॄन् आक्रष्टुं विभिन्नानां राजनीतिक दलानां नेतारः जनसभाः पथप्रदर्शन्यश्च कुर्वन्ति। भाजपेति दलस्य वरिष्ठ नेता प्रधानमन्त्री च नरेन्द्र मोदी श्वः जम्मूकश्मीरे एकं जनसमागमं सम्बोधयिष्यति। कांग्रेस दलनेत्री प्रियंका गान्धी श्वः केन्द्रशासित प्रदेशे एतस्मिन् जनसभाः सम्बोधयिष्यति। तत्रैव हरियाणायां 90 विधानसभासनेभ्यः मतदानं अक्टूबर मासस्य 5 दिनांके निर्धारितमस्ति। एतस्मिन् राज्ये अपि प्रचाराभियानं तीव्रं जातं। केन्द्रीय गृहमन्त्री अमित शाहः अद्य रेवाड़ी जनपदे एकां जनसभां सम्बोधितवान्। मैं आज आपके बीच में वादा कर जाता हूं, हरियाणा का एक भी अग्निवीर पेंशन वाली नौकरी के बगैर नहीं रहेगा। ये भारतीय जनता पार्टी का वादा है। भारत सरकार और हरियाणा सरकार मिलकर जितने भी अग्निवीर आएंगे वो सभी को पक्की पेंशन वाली सरकारी नौकरी देने का नरेंद्र मोदी जी का निर्णय है। अद्य विश्व पर्यटन दिवसः समाचर्यते। जनानां मध्ये पारस्परिक समन्वये अर्थव्यवस्थायाः प्रबलीकरणे पर्यटनस्य भूमिकां प्रख्यापयितुं प्रतिवर्षं सितम्बर मासस्य 27 दिनांके आमान्यते। अस्य वर्षस्य विषयो वर्तते पर्यटनं शान्तिश्च। अद्य नवदिल्ल्याम् अस्मिन् अवसरे आयोजिते एकस्मिन् कार्यक्रमे सम्बोधयन् उपराष्ट्रपतिः जगदीप धनखडः अकथयत् यत् पर्यटनं मानवतायाः बन्धनं कल्पयति, यत् अधुना अत्यन्तम् आवश्यकं शान्त्यर्थं च योगदानं करोति इति। असौ प्रावोचत् यत् वर्तमानकालिके सम्पूर्णे विश्वे शान्तेः उत्कण्ठा अस्ति इति। पर्यटनमन्त्री गजेन्द्र सिंह शेखावतः स्वसम्भाषणे अघोषयत् यत् तस्य मन्त्रालयः शीघ्रमेव देशस्य पर्यटनस्य सर्वांगीण विकासाय समर्पितां प्रमुखसूचीं प्रकाशयिष्यति इति। जनसमूहं सम्बोधयन् नागरिक विमानयान मन्त्री के राममोहन नायडुः अवदत् यत् विमानयान पर्यावरण व्यवस्था देशस्य आतिथ्यस्य प्रतिबिम्बरूपेण कार्यं करोति। अस्मिन् अवसरे धनखडवर्यः पर्यटन मन्त्रालयस्य विभिन्नान् उपक्रमान् प्रारब्धवान्। The theme this year is very thoughtful and bears huge contemporaneous relevance: tourism and peace. The theme underlines something very deep. It is connect amongst human resource, connect amongst people, people-to-people contact that is conducive for harmony, that generates an ecosystem of exchange of ideas, and therefore, rightly so, tourism contributes massively to peace. आन्ध्रप्रदेश प्रशासनेन तिरुमला मन्दिरस्य लड्डू प्रसादम् इत्यस्मिन् मोदके प्रयुक्तस्य घृतस्य अपमिश्रणम् अन्वेष्टुं भारतीय आरक्षि सेवाधिकारिणः सर्वश्रेष्ठस्य नेतृत्वे 9 सदस्यीय विशिष्ट अन्वेषण दलं निरमात्।
उत्तरप्रदेश बिहार महाराष्ट्र प्रदेशेषु अतिवृष्टया सामान्य जनजीवनम् अस्तव्यस्तं समजायत। उत्तरप्रदेशे वृष्टिसम्बद्ध घटनासु न्यूनातिन्यूनं 5 जनाः मृत्युम् उपगताः। मुख्यमन्त्रिणा योगी आदित्यनाथेन अद्य प्रातः वरिष्ठाधिकारिणाम् उपवेशनं विहितम्। अवसरेऽस्मिन् तेन वृष्टिं निधाय सतर्कतां संस्थापयितुम् अभिहितम्। राज्यस्य केषुचित् जनपदेषु गतदिनादेव महनीय वर्षा जायमाना आसीत्। राष्ट्रियान्वेषणाभिकरणेन अस्मिन् वर्षे जूनमासे जाते एकस्मिन् लोकयाने आतंकीयाक्रमणस्य अन्वेषणार्थम् अद्य जम्मूसम्भागस्य राजौरी रियासी जनपदानाम् अनेकेषु क्षेत्रेषु अन्वेषणकार्यं सम्पाद्यते। ध्यातव्यमस्ति यत् लोकयानमिदं रियासी जनपदस्य शिवखाड़ी मन्दिरात् प्रत्यागतान् तीर्थयात्रिणः नयति स्म तदा आतंकवादिनः प्रहारं कृतवन्तः। वित्तमन्त्रालयः ह्यः प्रकाशितायाम् अगस्तमासाय स्वीयायां मासिकार्थिक समीक्षायां निगदितं यत् राष्ट्रं प्रवर्तमाने वित्तीयवर्षे 6.5%तः 7% यावत् सकल गृहोत्पादस्य वृद्धिं प्राप्तुं सज्जमस्ति। एतस्मिन् प्रतिवेदने लिखितं यत् प्रथमे त्रैमासिके आर्थिकगतिः समेधमाना आसीत् या सर्वेषु कृष्येतर क्षेत्रेषु 5% यावत् वृद्धि समर्थनम् अमिलत्। वानरजनित संक्रमणात् केरलराज्ये 38 वर्षीयः एकः अन्यः युवकः अपि संक्रमितो जातः। सूत्रानुसारि असौ एकस्मिन् चिकित्सालये उपचाराधीनो वर्तते। अत्रावधौ राज्य स्वास्थ्य मन्त्री वीना जॉर्जः स्थितिं समीक्षितुं तिरुवनन्तपुरे एकम् उच्चस्तरीयोपवेशनं समाहूतवती। स्वास्थ्य विभागेन संक्रमितजनानां सम्पर्कसूची निर्मिता अपि च निवारकोपायाः प्रबलीकृताः। संक्रमणमिदं नैव प्रसारितव्यम् इति मनसि निध्याय जनाः सञ्चेतिताः भवेयुः इति प्रशासनेन राज्यस्य सर्वेषु 14 जनपदेषु पृथगावास सौविध्यानि संस्थापितानि। अवधेयं वर्तते यत् अस्य मासस्य 18 दिनांके मल्लपुरम जनपदस्य मञ्जेरी चिकित्सकीय महाविद्यालये एकस्मिन् जने अस्य संक्रमणस्य पुष्टि जाता। विश्व स्वास्थ्य संघटनेन वानरजनित संक्रमणं एमपॉक्स इति अन्ताराष्ट्रिय चिन्तायाः सार्वजनिक स्वास्थ्य आपत्कालः घोषितः। शिगेरू इशिबा इत्येषः अद्य लिबरल डेमोक्रेटिक पार्टीति दलस्य नेतृत्व निर्वाचने विजयम् अवाप्य प्रधानमन्त्री पदाय सुसन्नद्धो वर्तते। पूर्व रक्षामन्त्रिणा राष्ट्रवादी साने ताकाईचीं विरुध्य 15,200 मतदानैः विजयं सम्प्राप्तम्। 67 वर्षीयः इशिबा इत्येषः आगामि मासस्य संसदः उपवेशनानन्तरम् अग्रिम प्रधानमन्त्रित्वेन पदभारं ग्रहीष्यति। भारत उज्बेकिस्तान देशाभ्याम् अद्य ताशकन्दे द्विपक्षीय निवेश सन्धौ BIT इत्यस्योपरि हस्ताक्षरं विहितम्। सन्धिपत्रेऽस्मिन् वित्तमन्त्री निर्मला सीतारामन् इत्यनया सहैव उज्बेकिस्तानस्य उपप्रधानमन्त्रिणा हस्ताक्षरं विहितम्। भारत उज्बेकिस्तानयोः BIT सन्धिप्रपत्रं भारते उज्बेकिस्तानस्य निवेशकेभ्यः उज्बेकिस्ताने भारतस्य निवेशकेभ्यः उचित सुरक्षायाः आश्वासनं प्रददाति। अयं सन्धिः निवेशकेषु विश्वासं संवर्धयिष्यति। अनेन द्विपक्षीय निवेशे वृद्धेः मार्ग प्रशस्ती भविष्यति। इस्राएल देशेन हिजबुल्ला समूहं विरुध्य स्वसैन्याभियानं सजवीकृतम्। लेबनानदेशस्य स्वास्थ्य मन्त्रालयस्य प्रतिवेदनानुसारम् एतावता इस्राएल आक्रमणे 17 जनाः मृत्युम् उपगताः। साम्प्रतं इस्राएल देशस्य सेना हिजबुल्ला समूहस्य सैन्य क्षमतानाम् उपरि वरिष्ठ सैन्य प्रमुखाणामुपरि च ध्यानं केन्द्रयति। मकाऊ मुक्त बैडमिंटन प्रतिस्पर्धायां टीसा जॉली गायत्री गोपीचन्दः इत्यनयोः युगलेन ताइवानदेशीय सू ही यू वू लियो यू इत्येते पराजित्य उपान्त्यचक्रं समाविष्टम्। अपि च क्रिकेट प्रतिस्पर्धायां बांग्लादेशदलेन प्रथमे द्वन्द्वे 3 स्तोभानं हानिपुरस्सरं कानपुरे जातायां द्वितीयायाम् अन्तिमायां च क्रिकेट निकषस्पर्धायां भारतीयदलं विरुध्य 70,100 धावनांकाः समर्जिताः इति सूच्यते। इति वार्ताः।